प्रथमः स्वातन्त्र्यसङ्ग्रामः। आङ्ग्लानाम् ईस्ट् इण्डिया संस्थायाः गवर्नर् जनरल् डाल्हौसिना भारतीयराजैः क्रियमाणः दत्तपुत्रस्वीकारः शासनविरुद्धः, अतः सन्तानरहितानां राज्यं संस्थायाः अधीनं भविष्यति इति उद्घुष्टम्। एतेन अङ्कुशरहितेन शासनेन झान्सीराज्ञी लक्ष्मीबाई, नानासाहेब पेश्वे इत्यादयः राज्याधिकारात् च्युताः अभवन्। तस्मिन् एव अवसरे सहस्राधिकाः सैनिकाः आङ्ग्लानाम् अन्यायशासनम् असहमानाः तान् विरोद्धुं सज्जाः अभवन्। भारतपुरस्य सैनिकाः मङ्गलपाण्डे आङ्ग्लान् विरुध्य आत्मार्पणं कृत्वा अन्येभ्यः सैनिकेभ्यः प्रेरणां दत्तवान्। सर्वैः सैनिकैः सम्भूय सङ्घर्षः करणीयः इति नानासाहेबः काचित् योजनां कृतवान्। यदि झान्सीराज्ञी लक्ष्मीबाई नानासाहेबं द्रष्टुम् आगता आसीत्, तदा मीरत् मध्ये सैनिकैः सङ्घर्षः आरब्धः अस्ति इति वार्ता आगता। तदनन्तरं मीरत् नगरे ब्रिटिश् शासनस्य विरोधं कृत्वा तत्रत्यान् अधिकारिणः च मारयित्वा सैनिकाः उत्साहेन देहलीं प्रति प्रस्थितवन्तः। देहल्यां वर्तमानं ब्रिटिश् सेनाम् अपि जित्वा ते मोगलानाम् उत्तराधिकारिणं बहद्दूर् शावर्यं चक्रवर्तिनः स्थाने पुनः प्रतिष्ठापितवन्तः। बहद्दूर् शावर्यस्य अधिकारं स्वायत्तीकृत्यं तं कञ्चित् सामान्यं नागरिकं कृतवान्। ब्रिटिश् सर्वकारः अस्मिन् अवसरे असहायः सन् किमपि कर्तुम् अशक्नुवन् मौनम् आश्रितवान्। एतां वार्तां श्रुत्वा झान्सीराज्ञी लक्ष्मीबाई नानासाहेबम् एवम् उक्तवती। अग्रज, मीरत् नगरस्य युवकानां साहसकार्यं दृष्टवद्भिः अपि अस्माभिः इतः परं तूष्णीं भवितव्यं किम्? मार्गदर्शकस्य योग्यस्य नायकस्य अभावे अपि ते युवकाः एतादृशम् अपूर्वं कार्यं साधितवन्तः सन्ति। बुद्धिमान्, धैर्यवान्, साहसी भवान् एतदवसरे विश्वासपात्रैः अनुचरैः सह इतोपि अधिकं कार्यं साधयितुं निश्चयेन शक्ष्यति खलु इति। निश्चयेन राष्ट्रहितार्थं न केवलं मया भवत्या वा अपितु अस्मादृश्यैः देशभक्तैः बहुभिः आत्मार्पणं करणीयम् अस्ति। एषा भगवदिच्छा अपि भवतु। अधुना भवती निश्चिन्ता सती गत्वा आगच्छतु इति तस्याः आप्रच्छनं कृतवान् नानासाहेबः। लक्ष्मीबाई स्वराज्यं प्रति प्रस्थितवती। तया सह अङ्गरक्षकान् सेनान् च प्रेषितवान् नानासाहेबः। लक्ष्मीबाई सुरक्षिततया झान्सीनगरं प्राप्तवती। मीरत् नगरे सैनिकानां विद्रोहस्य अनन्तरं ब्रिटिश् जनाः जागरूकाः सन्तः स्थानीयानां चलनवलनानां कार्यकलापानां च निरीक्षणम् आरब्धवन्तः। तस्मिन् समये कानपुरे सैन्यस्य प्रमुखः व्हीलर् नामकः आङ्ग्लदलपतिः आसीत्। सः नानासाहेबं प्रति, यदि सैनिकाः अत्र विद्रोहम् आरभन्ते तर्हि भवान् मम साहाय्यं कर्तुं शक्नोति किम् इति पृष्ट्वा एकं पत्रं लिखितवान्। पूर्वं कदाचित् नानासाहेबः तस्य अनुकूलः एव आसीत्, किन्तु अधुना नानासाहेबः तस्मै एवम् उत्तरं लिखितवान्। यदि तादृशी परिस्थितिः उद्भवेत् तर्हि अलाहाबाद् प्रति अन्यं कञ्चित् ब्रिटिश् सेनाबाहुल्येन युक्तं प्रदेशं प्रति वा भवतः गमनम् उचितम् इति अहं भावयामि इति। एवं सूचनां दत्त्वा सः मौनम् आश्रितवान्। किन्तु व्हीलर् नानासाहेबस्य सूचनां गम्भीरतया न परिगणितवान्। तत्र ब्रिटिश् अधिकारिणः पूर्वं यथा व्यवहारं कुर्वन्तः आसन्
ततोऽपि घोरतरं दुःशासनम् आरब्धवन्तः। लघुदोषाणां निमित्तम् अपि घोरं दण्डनं हिंसां च दत्त्वा बहुधा अपमाननं कुर्वन्ति स्म। केचन तत्सर्वं सहनया सहन्ते स्म, पुनः केचन तदा विरोधं कुर्वन्ति स। विरोधं प्रकटितवत्सु तादृशेषु कश्चित् एकदा एवम् उक्तवान्, अयि भोः, भवन्तः पेश्वेवर्यम् अधिकाररहितं कुर्वन्तः सन्ति। अस्माकं हिंसया पेश्वेवर्ये अस्मदीया श्रद्धा न्यूना भविष्यति इति स्वप्ने अपि भवन्तः न भावयन्तु इति। पूर्वसज्जतारूपेण कानपुरे नूतनतया एकं दुर्गं निर्मातव्यम् इति निश्चितवान् व्हीलर्। निश्चयानुसारं कानपुरे वसतां ब्रिटिश् परिवाराणां वासार्थं तेषाम् आहारवस्तूनाम् आयुधानां च सङ्ग्रहणार्थं च अनुकूलस्य महतः दुर्गस्य निर्माणकार्यम् अपि आरब्धम्। महता वेगेन कार्यम् अनुवृत्तम् अपि, किन्तु तावती काले एव अपायः आपतेत् इति व्हीलर् न ऊहितवान् आसीत्। नानासाहेबस्य मित्रं तात्या टोपे, मन्त्री अजमुल्ला खानः, अन्ये केचन च मिलित्वा ब्रिटिश् जनाः यथा न जानीयुः तथा रहसि महतः विद्रोहस्य सज्जतां कृतवन्तः। ते एकस्मिन् दिने मध्यरात्रसमये कानपुर नगरे विद्यमानम् ईस्ट् इण्डिया संस्थायाः धनागारम् आयुधालयं च आवृतवन्तः। तदा तस्य रक्षकाः आङ्ग्लसैनिकाः गुलिकास्त्रप्रयोगम् आरब्धवन्तः। तदा प्रवृत्ते युद्धे केचन आक्रान्तवन्तः सैनिकाः मृताः। तथापि कासाञ्चित् घण्टानां युद्धस्य अनन्तरं तद्भवनं ते वशीकृतवन्तः। तद्वारा व्हीलर् तत्र विद्यमानान् ब्रिटिश् परिवारजनान् सूचितवान् यत् भवन्तः सर्वे रक्षणार्थं नूतनतया निर्मितं दुर्गं गच्छन्तु इति। ब्रिटिश् कुटुम्बाः गणेषु दुर्गं प्रति प्रस्थितवन्तः। तदा विद्रोहिणः केऽपि तान् न निरुद्धवन्तः, अपि च तेषां कमपि क्लेशम् अपि न दत्तवन्तः, यतः अस्माकं शत्रूणां च बलं ज्ञात्वा पश्चात् अस्माभिः कार्यप्रवृत्तैः भाव्यम्, न तु अस्माकम् इच्छानुसारम् इति नानासाहेबः तान् आज्ञापितवान् आसीत्। ब्रिटिश् जनानां सुरक्षिततया दुर्गस्य प्रवेशस्य अनन्तरं नानासाहेबः लुण्ठाकाः कानपुरस्य नूतनं दुर्गम् अपि आक्रमेयुः इति जागरयन् व्हीलराय पत्रम् एकं प्रेषितवान्। तद्दृष्ट्वा कश्चित् सहचरः नानासाहेबम् एवं पृष्टवान्, आक्रमणात् पूर्वम् एवं शत्रूणां जागरणं युक्तं किम् इति। युक्तम् एव, यद्यपि ते युक्ता अस्माकं देशम् आक्रान्तवन्तः सन्ति, तथापि अस्माभिः धर्ममार्गेण एव युद्धं करणीयम्। तेषां विरुद्धं यत् पदम् अग्रे निक्षिपामः तत्सर्वं बहिरङ्गतया एव भवति इत्यपि ते सूचनीयाः। तैः सह युद्धार्थं वयं सर्वदा सन्नद्धाः एव खलु। अतः अस्माकं सम्मुखीकरणाय तेभ्यः कश्चन अवकाशः दीयते चेत् न कोऽपि दोषः इति उक्तवान् नानासाहेबः। दुर्गस्य आक्रमणकार्यम् आरब्धम्। यद्यपि दुर्गस्य अन्तः विद्यमानाः सैनिकाः सुशिक्षिताः आसन्, तथापि ते आक्रमणकारिणं सम्मुखीकर्तुं न शक्तवन्तः। केषुचित् एव दिनेषु दुर्गे विद्यमानः शस्त्रसङ्ग्रहः समाप्तः। अन्ते पातुं जलम् अपि न आसीत् तेषाम्। अतः अनन्यगतिकया ब्रिटिश् अधिकारिणः सन्धिं कर्तुं सिद्धाः स्मः इति सूचयन्तः शान्तेः सङ्केतभूतं ध्वजम् उड्डायितवन्तः। शरणम् आगच्छन्तु इति नानासाहेबः तान् आज्ञापितवान्। अधिकारिणः दुर्गात् बहिः आगताः।
नानासाहेबस्य सैनिकाः तान् नानासाहेबस्य पुरतः आनीतवन्तः। तदा नानासाहेबः तान् उद्दिश्य, भवतां कार्यं समाप्तम्। अधुना भवद्भिः सह अस्माभिः कथं व्यवहरणीयम् इति भवन्तः अपक्षन्ते इति पृष्टवान्। वयम् अलाहाबादे अस्मदीयानां समीपं गमिष्यामः इति उक्तवन्तः ते अधिकारिणः। किञ्चित् कालस्य चर्चायाः अनन्तरं नानासाहेबः तस्य सहचारिणः च ततः ब्रिटिश् जनानां गमनाय अनुमतिं दत्तवन्तः। अनन्तरं तदर्थम् अपेक्षिताः सज्जताः अपि त्वरितम् एव आरब्धाः। नौकाः प्रयाणाय योग्याः यथा स्युः तथा समीकरणं कारयितुं किञ्चित् धनम् अपि दत्तवान् नानासाहेबः। एकस्मिन् दिने सूर्योदयसमये उपसहस्रम् आङ्गस्त्रीपुरुषाः अलाहाबादं प्रति प्रयाणाय नौकाम् आरूढवन्तः। तात्याटोपेः अनुमतिं प्राप्य नौकाः प्रयाणम् आरब्धवत्यः। किन्तु तदा आकस्मिकतया काचित् दुर्घटना प्रवृत्ता एव। प्रतिष्ठमानाः नौकाः द्रष्टुं सहस्राधिकाः जनाः नदीतीरे सम्मिलितवन्तः आसन्। तेषु ब्रिटिश् अधिकारिणां दौर्जन्यस्य कारणेन स्वस्य पितृसहोदरादीनां वियोगं प्राप्तवन्तः केचन आसन्। कानपुरे ईस्ट् इण्डिया संस्थायाः शासनं समाप्तम् इति वार्ता सर्वत्र प्रसृता आसीत् इति कारणेन परितः स्थितेभ्यः देशेभ्यः अपि केचन सैनिकाः तत्र आगतवन्तः आसन्। ते सैनिकाः अकस्मात् नौकायाम् उपविष्टानाम् उपरि गुलिकाप्रयोगम् आरब्धवन्तः। तेन प्रेरिताः अन्ये केचन जले उत्प्लुत्य नौकायां विद्यमानानां जले क्षेपणम् आरब्धवन्तः। केषुचित् एव क्षणेषु तद्भयानकम् एव अभवत्। एतान् सजीवं त्यजामः चेत् पुनः अन्यैः सहकारिभिः सह प्रत्यागत्य एते प्रतीकारं करिष्यन्ति इति संशयेन अन्ये केचन सैनिकाः तेषां निर्दयं मारणम् अपि आरब्धवन्तः। नानासाहेबेन विषयस्य ज्ञानात् पूर्वम् एव एतादृशं भयानकं कृत्यं प्रवृत्तम् एव। महिलाः बालाः च न मारणीयाः इति नानासाहेबः तान् हनननिरतान् जागरितवान् इति कारणेन 25,100 महिलाः बालाः च रक्षिताः अभवन्। नानासाहेबः तान् स्वगृहं नीत्वा तेषां वसतिभोजनादीनां व्यवस्थां कृतवान्। कानिचन दिनानि तान् स्ववेशे स्थापयित्वा पश्चात् सुरक्षिततया तान् अहलाबादं प्रति प्रेषितवान्। तात्कालिकरूपेण संस्थायाः शासनं परिसमाप्तिं गतम् इति कारणेन तस्य प्रदेशस्य शासकत्वेन नानासाहेबः जनैः नियुक्तः। समग्रनगरे एव उत्सवस्य वातावरणम् आसीत्। ब्रिटिश् जनानां पीडा शाश्वतरूपेण परिहृता अभवत् इति सर्वे चिन्तितवन्तः। ये ब्रिटिश् जनाः जीवन्तः सन्ति ते शीघ्रमेव स्वदेशं प्रति गमिष्यन्ति इति एकैकः अपि चिन्तितवान् आसीत्। अतः सर्वे महता सन्तोषेण आसन्। किन्तु कानपुरे यदा विजयोत्सवः प्रचलन् आसीत् तदा झान्सीनगरं प्रशान्तं न आसीत् अनुवर्तते।